नमस्कार मित्राणि, शुभसन्ध्या। वयम् आवर्षं यत्किमपि पठामः तस्य अन्ते मूल्याङ्कनं परीक्षाद्वारा एव भवति। बहूनामपि परीक्षायाः पूर्वमेव निवेदनम् आसीत् मूल्याङ्कनं पुनश्च परीक्षासन्दर्भे एकं स्वतन्त्र वीडियो आनयन्तु इति। अतः तेषाम् अनुरोधं स्वीकृत्य अद्य वयं परीक्षासन्दर्भे एव चर्चां कुर्मः, पुनः श्वः मूल्याङ्कनसन्दर्भे चर्चां कुर्मः। अयं भागः अत्यन्तं महत्त्वपूर्णः वर्तते। संस्कृतशिक्षणसन्दर्भात् एतस्मात् सन्दर्भात् प्रतिवर्षं 65 प्रश्नाः एव समागच्छन्ति। तर्हि आरम्भं कुर्मः, जानीमः परीक्षा इत्युक्ते का, परीक्षा कति विधा इत्यादि विषये चर्चामपि कुर्मः। संस्कृतशिक्षणे त्रयः महत्त्वपूर्णाः अंशाः भवन्ति। संस्कृति इति न प्रत्येकस्मिन् क्षेत्रे सा विज्ञानशिक्षणं भवतु, हिन्दीशिक्षणं भवतु, मातृभाषाशिक्षणं भवतु, यस्य कस्यापि भाषायाः शिक्षणं भवतु, प्रत्येकस्मिन् सत्रे त्रयः महत्त्वपूर्ण अंशाः भवन्ति। प्रथमः अस्ति पाठ्यक्रमः, यत् अस्माकं पाठ्यक्रमः अस्ति सः मुख्यः अस्ति। अनन्तरम् अस्ति शिक्षणपद्धतिः, अस्माकं ये पद्धतयः आश्रिताः सन्ति, प्रत्यक्षपद्धतिः, परोक्षपद्धतिः, अनुवादपद्धतयः, एते सर्वे पद्धतयः अनन्तरम् आगच्छन्ति। तृतीयः आगच्छति मूल्याङ्कनम् अथवा परीक्षणं। वयं कथं पाठितवन्तः, अस्माकं परीक्षणम् अथवा मूल्याङ्कनं परीक्षाद्वारा एव भवति। अर्थात् परीक्षां विना अस्माकं पद्धतिः सम्यक् आसीत् अथवा न आसीत्, अस्माकं पाठ्यक्रमः अपि सम्यक् आसीत् अथवा न आसीत्, एतेषु विषयेषु अपि वयं कदापि ज्ञातुं न पारयामः। तर्हि किं नाम परीक्षणं, पाठ्यक्रमः पुनश्च शिक्षणपद्धतिविषये अन्ये वीडियो सन्ति, तत्र भवन्तः द्रष्टुम् अर्हन्ति। इदानीं वयं केवलं पश्यामः परीक्षण तथा मूल्याङ्कनविषये। परीक्षणविषये चर्चां कुर्मः। अन्ते अपि परीक्षणसन्दर्भे ये प्रश्नाः अपि सन्ति परीक्षा उपयोगिनः, तेषाम् उपरि अपि चर्चाम् अहं करोमि। परीक्षाद्वारा किं भवति, छात्राणां स्तरः पुनश्च बुद्धिकौशलं पुनश्च कार्यशक्तिः च साकं तेषां प्रगतिविषये निर्धारणं कर्तुं भवति। अर्थात् परीक्षाद्वारा अस्माकं किं भवति, छात्राः कियत् पठितवन्तः, तेषां ज्ञानं कियत् अभवत्, वर्धनम् अभवत् अथवा न अभवत्, बुद्धिकौशलं तेषां बुद्धिः कियत् अस्ति, पुनश्च इत्यादि साकं तेषां प्रगति कथं भवति इत्यादि विषये अपि सर्वदा चर्चा भवति। अस्मासु यः कोऽपि यदि एतत्स्थानं प्रति CPT परीक्षां प्रति अपि आगच्छन्ति, तर्हि प्रतिवर्षं परीक्षां दत्वा एव एतत्स्थानं प्राप्नोति। शिक्षकता निमित्तम् अपि अस्माकं परीक्षायाः अनिवार्यता अस्ति। परीक्षां विना वयं सिद्धताम् अर्थात् वयं कदापि उद्योगमपि प्राप्तुं न शक्नुमः इदानीन्तकाले। अतः परीक्षा काचित् एकः अत्यन्तं महत्त्वपूर्णः अंशः एव वर्तते अस्माकं जीवने। अर्थात् परीक्षाद्वारा किं भवति, छात्राणां ज्ञानस्य स्तरं वयं ज्ञातुं पारयामः, पुनश्च तेषां बुद्धिकौशलविषये अपि ज्ञातुं पारयामः। इदानीम् अग्रे पश्यामः, परीक्षा कति विधा इति विषये किञ्चित् सामान्यरूपेण चर्चां कुर्मः। परीक्षा यत् भवति सा भवति द्विविधा। एतत् किञ्चित् स्मरणे वयं स्थापयामः। परीक्षा मुख्यतः किं भवति, द्विविधा भवति। एका अस्ति लिखितपरीक्षा, अन्या एका भवति मौखिकपरीक्षा। लिखितपरीक्षा अपि द्विविधा भवति। एका अस्ति लिखितनिबन्धपरीक्षा, अन्या एका अस्ति वस्तुनिष्ठपरीक्षा। वयं सर्वेपि स्वजीवनकालाभ्यन्तरे एतादृशपरीक्षाणाम् अपि सम्मुखीनम् अपि कृतवन्तः इति चिन्तयामि। तथैव मौखिकपरीक्षा शलाकापरीक्षा भवति, पुनश्च साक्षात्कारः भवति। उभयोः परीक्षाविषये भवन्तः सामान्यरूपेण जानन्ति। ये केपि यदि इदानीं शिक्षकतां कर्तुम् अत्र यदि समागताः सन्ति, ते अपि शलाकापरीक्षा तु मध्ये कदाचित् भागं न नीतवन्तः इति चिन्तयामि, किन्तु साक्षात्कारः तु अवश्यं कदाचित् कृतवन्तः एव। पुनश्च लिखितनिबन्धपरीक्षा मध्ये अपि सर्वे भागं गृहीतवन्तः एव। यथा प्रथमकक्षातः 10वी पर्यन्तं भवति विद्यालयस्तरे सर्वत्र लिखितनिबन्धपरीक्षा भवति। वस्तुनिष्ठपरीक्षा सा परीक्षा अपि भवति। इदानीं पश्यामः लिखितनिबन्धपरीक्षा विषये सामान्यरूपेण चर्चां कुर्मः। प्राचीनकालात् आरभ्य संस्कृतभाषायां निबन्धरूपं प्रश्नानाम् अत्यधिकं प्रयोगं भवति स्म। प्राचीनकालात् पश्यन्तु इदानीं पर्यन्तं सर्वत्र किं भवति, लिखितनिबन्धपरीक्षायाः प्रयोगः सर्वत्र भवति एव, अत्र संशयः एव नास्ति। प्राचीनकालात् पश्यन्तु, तदा आरभ्य इदानीं पर्यन्तं संस्कृतस्य यत्र कुत्रापि पाठनं चलति तत् सर्वत्र एव लिखितनिबन्धप्रश्नानाम् अत्यधिकं प्रयोगं भवति। निबन्धप्रश्नाः किं भवन्ति, किन्तु परवर्तिकाले किम् अभवत्, निबन्धरूपकप्रश्नाः 50 अभवन्, पुनश्च अत्र अण्डानम् इति अङ्कस्थाने अण्डः इति अभवत्। अस्तु, निबन्धरूपप्रश्नाः ये सन्ति ते 50%, पुनश्च अनन्तरं वस्तुनिष्ठप्रश्नाः 50। अन्यथा प्रायः अस्माकं पूर्वमेव ये प्रश्नाः आसन् 100 अङ्कानां प्रश्नः आसीत्, सम्पूर्ण 100 अङ्कानां प्रश्नः एव निबन्धरूपकम् आसीत्। किन्तु परवर्तिकाले किं भवति, 50 अङ्कानां वस्तुनिष्ठप्रश्नाः पुनश्च 50 प्रश्नाः
लिखितनिबन्धरूपम् एव आसीत्। इदानीं लिखितनिबन्धरूपस्य के गुणाः सन्ति इत्यादि विषये किञ्चित् चर्चां कुर्मः। किं भवति, प्राथमिकस्तरात् आरभ्य महाविद्यालयस्तरपर्यन्तम् उत्तीर्णता विषये एता परीक्षा मूर्धन्यस्थानम् आवहन्ति। संशयः नास्ति, प्राथमिकस्तर अर्थात् प्रथमकक्षातः आरभ्य महाविद्यालयस्तरपर्यन्तम् एषा परीक्षा मूर्धन्यस्थानम् अर्थात् उच्चतमस्थानं वहनं करोति। पुनः स्वीयान् भावान् स्वेच्छया प्रकटीकर्तुं शक्यते। लिखितनिबन्धपरीक्षाद्वारा अस्माकं मनसि या भावना अस्ति तां भावनाम् अपि वयं स्वेच्छया स्व इच्छया अपि तत्सर्वं परीक्षापुस्तिकायाम् अपि प्रकाशयितुं शक्नुमः। पाठ्यक्रमः पूर्णतया न अध्येतव्यं। पाठ्यक्रमम् अर्थात् विषयवस्तुं पूर्णतया न पठितव्यम्। ये केपि अस्मासु परीक्षां यदि दत्तवन्तः ते जानन्ति एव लिखितनिबन्धपरीक्षा यदि 5 पाठाः सन्ति तेषु छात्राः किं कुर्वन्ति, प्रथमविषयत्रयं पठन्ति, अन्तिमविषयद्वयं यदि त्यजन्ति चेत् अपि चलति। किमर्थं नाम एतस्मात् सन्दर्भात् यदि प्रश्नाः आगच्छन्ति चेत् अनिवार्यरूपेण लिखामः, अन्यभागद्वयं त्यजामः। तस्मात् सन्दर्भात् यदि आगच्छति चेत् विकल्परूपेण तस्य उत्तरमपि लिखितुं शक्नुमः। अतः सम्पूर्णपाठ्यक्रमस्य अपि पठनस्य आवश्यकता नास्ति। पुनश्च भाषितसंस्कृतस्य विकासो भवितुम् अर्हति। अर्थात् अनया परीक्षाद्वारा किं भवति, यदि संस्कृतपरीक्षा अस्ति, संस्कृतं यदि संस्कृतभाषया वयं लिखामः तर्हि भाषितसंस्कृतस्य अस्माकं भाषितसंस्कृतस्य अपि भाषित अर्थात् कथनसंस्कृतस्य या कापि भाषा भवतु भाषितस्य भाषणस्य अभ्यासः स्वयमेव आगच्छति एव। अधीतान् अंशान् यथा कथं घण्टात्रये लेखितुम् अवकाशः अस्ति। यद्वयम् अधीतवन्तः तत् सर्वं वयं 1-3 घण्टा अभ्यन्तरे एव सम्पूर्णरूपेण तत्र प्रकाशयितुं समर्थाः। पुनश्च अल्पः अङ्कः आगतः चेत् पुनः मूल्याङ्कने अधिकान् अङ्कान् सम्पादयितुं शक्यते। बहुवारमपि एतस्य उदाहरणं वयम् अन्यत्रापि दृष्टवन्तः सर्वत्र। कदाचित् शिक्षकः 7 अङ्कानां प्रश्नः अस्ति, तत्र यदि शिक्षकः 5 अङ्कान् ददाति, वयं पुनः गत्वा यदा वदामः तदा शिक्षकः 5 स्थाने पुनः 7 ददाति। अतः वयं यत्किमपि लिखितवन्तः तस्य पुनः मूल्याङ्कनं कुर्मः चेत् तेन अधिक अङ्कान् वयं प्राप्तुं शक्नुमः। लिखितनिबन्धपरीक्षायां के दोषाः आसन्? छात्राः परीक्षार्थं प्रस्तुताः भवन्ति न तु ज्ञानार्जनाय। ये छात्राः भवन्ति ते किं कुर्वन्ति, केवलं परीक्षायाः प्रस्तुताः भवन्ति। विकल्पस्थाने आगच्छति, कदाचित् लाङ्ग् क्वश्चन् प्रश्नः आगच्छति। लिखितनिबन्धपरीक्षा मध्ये के अंशाः सन्ति इत्युक्ते लाङ्ग् टैप् आफ् प्रश्न क्वश्चन् भवति, प्रश्नाः भवन्ति, दीर्घ उत्तरमूलक, संक्षिप्त उत्तरमूलक, एते सर्वे एव सम्बन्धः भवति लिखितनिबन्धपरीक्षायाः अंशाः वर्तन्ते। अत्र किं भवति, ये छात्राः भवन्ति ते परीक्षार्थं प्रस्तुताः भवन्ति न तु ज्ञानार्जनाय। पुनः प्राप्ताङ्काः योग्यतापूर्वकं न भवेयुः। यत् अङ्कान् वयं प्राप्तवन्तः तद् अस्माकं योग्यतानुगुणं कदाचित् भवति, कदाचित् न भवति। कश्चित् अक्षरं सुन्दरम् अस्ति, तदनुगुणं सः अपि अङ्कान् प्राप्नोति। कश्चित् अक्षराणि असुन्दराणि सन्ति, अतः सः तद् अङ्कान् अपि न प्राप्नोति, उत्तम अङ्कान् अपि न प्राप्नोति, यद्यपि तस्य विषयः सम्यक् अस्ति। अतः प्राप्ताङ्काः योग्यतापूर्वकमपि कदाचित् न प्राप्तं भवति। अग्रे अस्ति अङ्कपर्याप्तम् अङ्कप्राप्त्यर्थं कण्ठस्थीकरणाय पृच्छः प्रदीयते। ये अङ्काः सन्ति, पुनश्च अङ्कानां प्राप्त्यर्थमपि किं भवति, कण्ठस्थीकरणाय अपि पृच्छः आवश्यकता भवति। केचन तादृशाः अपि भवन्ति ये सम्पूर्णं विषयं रटनं कुर्वन्ति। यथा बाल्यकाले अस्मासु अपि केचन सन्ति ये रचनां भवतु, रचना इत्युक्ते प्रबन्धः अथवा सरलार्थ भवतु, दीर्घोत्तरमूलक, एते सर्वेपि रटनं वयमपि कुर्वः आसन्। अतः अस्माकमपि तस्मिन् काले रटनप्रक्रिया आसन् एव। पुनश्च अग्रे किम् अस्ति, अल्पान् प्रश्नान् चयनं कृत्वा तान् एव पठन्ति, ते बहून् विषयान् न जानन्ति। एतदपि सत्यमस्ति। अस्मासु अपि ये PG मध्ये भवतु, इत्युक्ते आचार्यमध्ये अथवा शिक्षाशास्त्रीसमये भवतु, 5-7 प्रश्न विगतवर्षस्य प्रश्नपत्रस्य अपि अभ्यासं कृत्वा तदनुगुणमपि सिद्धतां कृत्वा गच्छन्ति। अतः सामान्यरूपेण वदामः चेत् सम्पूर्णविषयं पठितुं केऽपि न इच्छन्ति, सर्वे केवलं सारांशं पठितुम् इच्छन्ति। अग्रे अस्ति वर्षपर्यन्तम् अध्ययनस्य आवश्यकता अपि नास्ति। एतत्तु सत्यमेव, यतोहि ये निबन्धं लिखन्ति ते परीक्षायाः पूर्वदिवसे अपि किमपि पठित्वा गच्छन्ति चेत् सामान्यरूपेण तदपि तत्र यदि संस्थापयन्ति चेत् अपि तेनापि अङ्कान् आगच्छति। अतः वर्षस्य अपि अध्ययनस्य आवश्यकता नास्ति। परीक्षायाः पूर्वदिवसे अपि केचन पठित्वा गच्छन्ति, उत्तम अङ्कान् आनयन्ति। अर्थात् तत्र कण्ठस्थीकरणस्य आवश्यकता भवति।
अथवा यत्किमपि लिखन्ति तत्र शिक्षकः अङ्कान् ददाति। अतः तथैव एषा परीक्षा उपयोगी न भवति। अग्रे अस्ति वस्तुनिष्ठपरीक्षा। निबन्धपरीक्षायाः लिखितपरीक्षायाः कश्चन अंशः वर्तते वस्तुनिष्ठपरीक्षा। वस्तुनिष्ठपरीक्षायाः प्रकाराः विषयाः प्रारम्भिकसमये अत्र लिखिताः सन्ति। बहुसमाधानप्रश्नाः अर्थात् विकल्पयुक्तप्रश्नाः, रिक्तस्थानपूरणं, सत्यसत्यनिर्णयः अर्थात् ट्रू एंड फॉल्स, पुनश्च सत्य असत्य चिह्नयोः स्थापनं, स्तम्भमेलनं, पुनश्च समीचीनार्थम् अधोरेखाङ्कनम् अर्थात् रेखाङ्कितपदानां शुद्धीकरणं, पुनश्च एकेन पदेन वा वाक्येन समाधानप्रदानं, वचनान्तरे शब्दधातूरां लेखनं, संधिविच्छेदः संस्कृतविषये अत्र वर्णितः अस्ति एव, संधिविच्छेदः, प्रकृतिप्रत्ययनिरूपणम्, एकपदेन प्रकाशनम्, एते सर्वे वर्तन्ते वस्तुनिष्ठपरीक्षायाः अंशाः। एतस्याः परीक्षायाः गुणाः के सन्ति सामान्यरूपेण चर्चां कुर्मः। नूतनमूल्याङ्कनस्य अनुगुणं वस्तुनिष्ठपरीक्षाणां कृते प्राथम्यं प्रदीयते। अर्थात् नूतनमूल्याङ्कनम् अनुगुणं वस्तुनिष्ठपरीक्षार्थं किं भवति, प्राधान्यता भवति। छात्राः वस्तुनिष्ठपरीक्षार्थं यदि सम्पूर्णपाठ्यक्रमस्य अध्ययनं न कुर्युः ते परीक्षायाम् अपि उत्तीर्णः भवितुमपि न अर्हन्ति। किमस्ति अत्र, यदि ते सम्पूर्णपाठ्यक्रमं यदि न पठन्ति तर्हि कदापि ते परीक्षायामपि उत्तीर्णः न भविष्यति। उदाहरणरूपेण वदामि, 2020-21 मध्ये केऽपि छात्राः यूट्यूब् द्वारा अथवा अन्यमाध्यमद्वारा OSSTT निमित्तं CDP पाठ अर्थात् सैकोलॉजी डेवलपमेंट यद् अस्ति, सैकोलॉजी पाठ अस्ति, तद् पठित्वा ये गतवन्तः, पेडागोजी पाठ अस्ति, क्षम्यतां, तद् पाठ ये पठित्वा गतवन्तः, ऐसम किमत् प्रश्नाः पुस्तकात् एव आसन् एव, बहु कठिनाः प्रश्नाः आसन्, ते सामान्यरूपेण केवलम् अंशान् एव दृष्ट्वा गतवन्तः, अतः उत्तमरूपेण अपि अङ्कान् न आनीतवन्तः। अतः वस्तुनिष्ठपरीक्षायां किं भवति, सम्पूर्णविषयः सम्पूर्णपाठ्यक्रमः एव अस्माकम् अध्येतव्यं। यदि केवलं केचन अंशान् यदि पठामः तर्हि कदापि अङ्कान् आगन्तुं न शक्नोति। निबन्धपरीक्षायां तथा भवितुम् अर्हति, किमपि तत्र वयम् अस्माकं भावं तत्र प्रकटयितुं शक्नुमः, किन्तु वस्तुनिष्ठपरीक्षायां सम्पूर्णपाठ्यक्रमस्य पठनीयम्, अन्यथा अङ्कान् कदापि सम्यक्तया न आगमिष्यति। एता परीक्षा किं भवति, विश्वसनीया भवति। मुख्यतः एषा परीक्षा किं भवति, विश्वसनीया भवति। यतोहि अत्र किं भवति, छात्रः सम्पूर्णपाठ्यक्रमस्य अध्ययनं कृतवान् अथवा न कृतवान् इत्यादि विषये वयं ज्ञातुं पारयामः। अतः सम्पूर्णविषय एषा परीक्षा विश्वसनीया भवति। अधुना प्रवेशपरीक्षासु अन्यासु विभिन्नासु परीक्षासु च वस्तुनिष्ठप्रश्नाः भवन्ति। सत्यमेव, प्रवेशपरीक्षा अथवा एन्ट्रन्स् एग्जाम्, पुनश्च अन्ये ये केऽपि अन्य या कापि परीक्षाः सन्ति तत्र सर्वत्रापि वस्तुनिष्ठप्रश्नाः एव आगच्छन्ति। आभिः परीक्षाभिः छात्राः सक्रियाः भवेयुः, लेखने क्लेशः अपि नास्ति। अनया परीक्षाद्वारा किं भवति, छात्राः सक्रियाः अपि भवन्ति, अत्रापि संशयः न वर्तते। पुनश्च लेखने अपि क्लेशः नास्ति, कष्टमपि छात्राः न अनुभवन्ति। यथा निबन्धलेखने कष्टम् अनुभवं कुर्वन्ति, यथा घण्टात्रयम् अस्ति तावत् समयाभ्यन्तरे 5 लाङ्ग् क्वश्चिन् लेखनीयं, 7-5 अङ्कानाम् उत्तरं दातव्यम्, अतः कदाचित् कष्टं भवति। किन्तु वस्तुनिष्ठपरीक्षामध्ये किं भवति, केवलं चयनं करणीयं, किं सम्यक् अस्ति तदेव केवलं चयनम्, अतः लेखने क्लेशः तथा न भवति। अधीतः विषयः चिरकालं यावत् मनसि स्थापयितुं शक्यते। ये केऽपि विषयाः सन्ति तान् विषयान् अपि वयं चिरकालपर्यन्तम् अपि अस्माकं स्मरणे संस्थापयितुम् अपि शक्नुमः। अतः एते सर्वे आसन् तस्य वस्तुनिष्ठपरीक्षायाः केचन गुणाः। के दोषाः सन्ति वस्तुनिष्ठपरीक्षायां, सर्जनात्मकशक्तिः विलुप्ता भवति, अत्रापि संशयः नास्ति। सर्जनात्मक अर्थात् रचनात्मक, वयं रचनां यत् कुर्मः सा शक्तिः किं भवति, विलुप्ता भवति। अतः रचनात्मककौशलस्य अत्र हानिः भवति, सत्यमेव। द्वितीयमस्ति शुद्धम् अशुद्धम् ऊहाधारेण लिख्यन्ते चेदपि समीचीनं। 4 विकल्पाः सन्ति, तत्र किमपि आप्शन् वयं तत्र क्लिक् कुर्मः, अनेनापि सम्यक् उत्तरम् आगच्छति। उदाहरणरूपेण मम एकः मित्रम् आसीत्, सः जनरल् केटगरी मध्ये न आसीत्, सः OSSTT मध्ये किमपि न पठितवान्, सम्पूर्णपरीक्षापर्यन्तं भ्रमन्तः आसदेव सः। अनन्तरं परीक्षायां गतवान्, तत्र केवलं संस्कृतविषयमेव सः दृष्टवान्, पेडागोजी मध्ये सम्पूर्णमेव ऊहारूपेण, ऊहा इत्युक्ते केवलं स्वेच्छा एव टिक् कृत्वा आगतवान्। गृहमागत्य पश्यति 25 अङ्कान् सम्यक् अस्ति, इदानीं 75 क्वालिफै आसीत्, सः क्वालिफै अभवत्। अतः
ऊहाधारेण अपि लिख्यन्ते चेत् अपि अत्र सम्यक् भवति। अतः एषा एका समस्या अत्र अस्ति। पुनश्च सुलभतया अन्यान् दृष्ट्वापि लेखितुम् अवकाशः अस्ति। अत्रापि केचन बहु धृताः भवन्ति, उपविशन्ति, अन्यान् अपि दृष्ट्वा कः कथं लिखति तदपि ते दृष्ट्वा अपि लेखितुम् अर्हन्ति। अतः दृष्ट्वा अपि लेखने अत्र अवकाशः अस्ति। ऐसा अस्ति लिखितनिबन्धपरीक्षा समये सन्दर्भे। अग्रे अस्ति मौखिकपरीक्षा। यथा लिखितपरीक्षा द्विविधा तथैव मौखिकपरीक्षा अपि द्विविधा अस्ति अस्माकं। मुख्यादिमुख्य संस्कृतशिक्षणे, संस्कृतशिक्षणे एव शलाकापरीक्षा प्रचलति, अन्यपरीक्षासु शलाकापरीक्षा नास्ति। मौखिकपरीक्षा किं भवति? द्विविधा अस्ति। एका अस्ति साक्षात्कार, पुनश्च अस्ति शलाकापरीक्षा। प्राचीनकालात् आरभ्य एव अस्माकं देशे मौखिकपरीक्षा भवन्ति, अत्रापि संशयः नास्ति। प्राचीनगुरुकुलेषु अपि यदा शिक्षणं समाप्तं भवति तदापि शिक्षकाः ये सन्ति ते छात्राणां मौखिकपरीक्षां कृत्वा एव प्रेषयन्तः आसन्। साक्षात्कारे अपि यथा परीक्षा आयोजनं भवति, अत्रापि संशयः नास्ति। यत्र कुत्र भवन्तः गच्छन्तु, तत्र ते किं कुर्वन्ति? साक्षात्कारं कृत्वा एव तस्य चयनं भवति। पुनश्च छात्राणां व्यक्तित्वं, भाषणकौशलं, भावप्रकटनम्, उच्चारणनैपुण्यं च स्पष्टतया ज्ञातुं शक्यते। इतोपि छात्राणां यद् व्यक्तित्वम् अस्ति, पुनश्च भाषणकौशलं, ते व्यक्तित्वम् इत्युक्ते पर्सनालिटी, पुनश्च तस्य भाषणशैली कियत् सम्यक् अस्ति। कदाचित् केचन शिक्षकता निमित्तम् आगच्छन्ति किन्तु मुखात् किमपि न आगच्छति, कक्षां प्रति गच्छन्ति चेत् भयं कुर्वन्ति। अतः तस्मिन् क्षेत्रे किं भवति? इंटर्व्यू भवति। स पठित्वा बहु ज्ञानं लब्धवान्, परीक्षा मध्ये उत्तम अङ्कान् अपि आनयति। पुनश्च वस्तुनिष्ठपरीक्षा अस्ति, तत्रापि सम्यक् अङ्कान् आनयति, किन्तु यदा कदापि इंटर्व्यू प्रति गच्छति तत्र तस्य किं मनसि भयं भवति, अतः सः तत्र उत्तीर्णतां न प्राप्नोति। अतः स्वस्य व्यक्तित्वं, सः कीदृशव्यक्ति अस्ति, पुनश्च भाषणकौशल, तस्य भाषणकौशल भाषणकौशलं कीदृशम् अस्ति, पुनश्च भावप्रकटनमपि तस्य कथम् अस्ति, उच्चारणे तस्य कियत् शुद्धता अस्ति इत्यादि सर्वेषु विषयेषु वयं ज्ञातुं शक्नुमः मौखिकपरीक्षाद्वारा। प्रारम्भिकसमये पश्यामः अत्र के गुणाः सन्ति। भाषणे स्वैर्यं, धैर्यं च सम्पादयितुं शक्यते। यदि भाषणं ददाति चेत् तत्र स्वस्य दक्षतामपि सः प्रदर्शयितुं शक्नोति। सभाकम्पं दूरीं कर्तुं शक्यते। यत् सभाकम्पः अस्ति तदपि दूरीं कर्तुमपि सः समर्थः भवति। पुनश्च सभासु, वेदिकासु च अनवरतं सम्भाषणं कर्तुं शक्यते। यदि एकः कश्चन यदि मौखिकपरीक्षायां यदि भागग्रहणं करोति, अनन्तरं सः सभासु, वेदिकासु, वेदिका अर्थात् यः मञ्चस्थकार्यक्रमः भवति, तत्रापि सः अनवरतं भाषणम् अर्थात् वक्तुमपि समर्थः भवति। उन्नतस्तरे एताः परीक्षा लाभदायका भवन्ति। उन्नतस्तरे अर्थात् यथा UPSC अस्ति, तादृशेषु स्तरेषु एताः परीक्षा सम्यक् सन्ति एव। अन्य लघुस्तरे यथा कश्चन पियोन् उद्योगनिमित्तं भवतु, अथवा लघुस्तरे एषा परीक्षा सम्यक् नास्ति, किन्तु उच्चतमस्तरे उन्नत्यार्थम् एषा परीक्षा बहु सम्यक् अस्ति। एते केचन गुणाः आसन्। अत्र के दोषाः सन्ति? भाषणे कदाचित् सहजसमाजप्रभावकारणेन यथार्थं वक्तुं समर्थः न भवति। केचन तादृशः ज्ञानी जनाः अपि भवन्ति येषां भाषणे तथा दक्षता नास्ति, ते तथा वक्तुं न समर्थाः सन्ति, किन्तु यस्मात् कारणात् तेषां चयनं न भवति। अतः एषा एका समस्या अत्र अस्ति। पुनश्च अधितं सर्वमौखिकपरीक्षासमये परीक्षितुं न शक्यते। वयं सम्पूर्णं संस्कृतस्य बहून् शास्त्रान् वयम् अधीतवन्तः, किन्तु प्रश्नकर्ता कीदृशः प्रश्नः तत्र पृच्छति तत्रापि संशयः अस्ति। अतः एतत् सर्वम् अस्माकमपि ध्यानेन धारणीयं, सर्वमपि अस्माकं स्मरणे स्थापनीयम्। अत्र के दोषाः सन्ति, के गुणाः सन्ति, एतत् सर्वमासीत् मौखिकपरीक्षायाः अंशः। अग्रे अस्ति शलाकापरीक्षा। शलाकापरीक्षा तु जानीमः एव, संस्कृतसाहित्यक्षेत्रे एव एषा परीक्षा प्रचलति। किं भवति एषा परीक्षा कथं चलति? मौखिक अन्तर्गतम् अस्ति। लघुकाष्ठखण्डम् एकं शिक्षकः स्वीकरोति, अनन्तरं तदेव काष्ठखण्डं पुस्तकस्य मध्ये कुत्रचित् अपि स्थापयति। तदनु किं करोति? छात्रः यस्मिन् पृष्ठमध्ये शिक्षकः लघुकाष्ठखण्डं स्थापयति तद् पृष्ठमेव सम्पूर्णरूपेण वक्तव्यम्। एषा एव अस्ति शलाका। काष्ठखण्डमेव वयं शलाका इति वदामः। अर्थात् मौखिकरूपेण एव शिक्षकः काष्ठखण्डं पुस्तकाभ्यन्तरे स्थापयति, अनन्तरं छात्रः सम्पूर्ण तद् पृष्ठमेव वदति। कदाचित् वयं चिन्तयामः एषा परीक्षा अत्यन्तं कठिना इति, किन्तु अत्रापि बहु ज्ञानीजनाः सन्ति। अतः एते सर्वे एव आसन् एव परीक्षासम्बन्धीय केचन मुख्य अंशाः। यथा पूर्वमेव उक्तवान्, परीक्षा द्विविधा, लिखितमौखिकपरीक्षा। लिखितपरीक्षा अपि द्विविधा, तत्र लिखितनिबन्धपरीक्षा पुनश्च वस्तुनिष्ठपरीक्षा।
तत्रापि पुनः मौखिकपरीक्षा अपि द्विविधा, शलाकापरीक्षा, मौखिकपरीक्षा। इदानीं प्रश्नोत्तरान् केचन प्रश्नाः सन्ति, तेषां विषये अपि चर्चां कुर्मः। निबन्धात्मकपरीक्षा अपेक्षया का परीक्षा विश्वसनीया कथ्यते? अर्थात् निबन्धपरीक्षा अपेक्षया का परीक्षा विश्वसनीया भवति? वस्तुनिष्ठपरीक्षा, भाषणपरीक्षा, साक्षात्कारपरीक्षा, लिखितपरीक्षा। किञ्चित् स्पष्टतां कुर्मः। परीक्षा द्विविधा, पूर्वम् उक्तवान्, निबन्धात्मक पुनश्च मौखिक। अत्र क्षम्यतां, लिखितपरीक्षा, मौखिकपरीक्षा। लिखितपरीक्षा अपि द्विविधा, निबन्धपरीक्षा, वस्तुनिष्ठपरीक्षा। अतः निबन्धात्मकपरीक्षायाः विकल्पः कः भवति? निबन्धात्मकपरीक्षायाः विकल्पः भवति वस्तुनिष्ठपरीक्षा। वस्तुनिष्ठपरीक्षा एव निबन्धपरीक्षा अपेक्षया विश्वसनीया भवति। अग्रिमः प्रश्नः, परीक्षां द्विविधं, मौखिकम् अपरमेकं किम्? प्रश्नः 2016 वर्षे OSSTT प्रश्नपत्रे एव आसीत्। परीक्षणं द्विविधम्, एकमस्ति मौखिकं, द्वितीयं कथितमपि मौखिकम् अस्ति, वर्धितं लिखितस्य अंशविशेषः अस्ति, भाषितमपि मौखिकमेव वर्तते। अतः एतद्द्वयं न भवति, सम्यक् उत्तरं भवति लिखितम् इति। लिखितमेव अत्र सम्यक् उत्तरं भवति। अग्रिमः प्रश्नः, केन छात्राणां शारीरिक मानसिक बौद्धिक अंशान् ज्ञातुं शक्यते? कया पद्धत्या वयं छात्राणां शारीरिक मानसिक बौद्धिक अंशान् ज्ञातुं शक्यते? मूल्याङ्कनद्वारा वयं छात्राणां मानसिक बौद्धिक विषये ज्ञातुं पारयामः। ज्ञानविषये परीक्षा, किन्तु मानसिक बौद्धिक अंशान् ज्ञातुं मूल्याङ्कन एव आवश्यकः। अग्रिमः प्रश्नः, कदा पूर्णपाठ्यक्रमस्य अध्ययनस्य आवश्यकता अस्ति? क्षम्यतां, कस्मिन् काले सम्पूर्णपाठ्यक्रमस्य पठनस्य आवश्यकता नास्ति। यदि निबन्धप्रश्नाः सर्वे भवन्ति चेत्, वस्तुनिष्ठप्रश्नाः यदि सर्वे भवन्ति चेत्, मौखिकप्रश्नाः यदि सर्वे भवन्ति चेत् उपयुक्तेषु किमपि न। अत्र किञ्चित् न भिन्नरूपेण भवति, अत्रापि प इत्यस्य स्थाने म अभवत्। अत्र भवन्तः अपि उत्तरं जानन्ति, उत्तराणि जानन्ति, कामेण्ट् बाक्स् मध्ये अपि लेखितुम् अर्हन्ति। अत्र सम्यक् उत्तरं भवति। निबन्धप्रश्नाः यदि सर्वे भवन्ति चेत् तत्र सम्पूर्णपाठ्यक्रमस्य अपि अध्ययनस्य आवश्यकता अपि न भवति, यतोहि अर्धमपि पठित्वा कश्चन उत्तमान् अङ्कान् आनेतुमपि शक्नोति। अग्रिमः प्रश्नः अस्ति, कस्यां परीक्षायां छात्रः स्वीयान् भावान् स्वेच्छया प्रकटयितुं शक्यते? स्वस्य भावं छात्रः कुत्र सम्पूर्णरूपेण प्रकाशनं कर्तुं शक्नोति? यदि वस्तुनिष्ठपरीक्षायां, मौखिकपरीक्षायां, शलाकापरीक्षायां, लिखितनिबन्धपरीक्षायां स्वभावं वयं केन प्रकाशनं कुर्मः? अभिव्यक्तिद्वारा एव वयं प्रकाशनं कुर्मः। तत्र यदि वस्तुनिष्ठप्रश्नाः सन्ति चेत् तत्र पूर्वनिर्धारित उत्तराणि सन्ति, पूर्वमेव तत्र उत्तराणि सन्ति, अस्माकं केवलं तत्र चयनं करणीयमेव। अस्माकं भावं कदा वयं प्रकटनं कुर्मः? यदा लिखामः, भाषणं दद्मः। अत्र भाषणम् इति तु नास्ति एव, भाषणार्थं तु अत्र सुयोगः एव नास्ति। मौखिकपरीक्षा भवति, किन्तु मौखिकपरीक्षायामपि तत्र यः अस्ति साक्षात्कारः, तत्र यः निरीक्षकः अस्ति तस्य अनुगुणं वदामः, अतः मौखिकपरीक्षा अपि न भवति। शलाकापरीक्षा तु अत्रापि उत्तराणि निर्दिष्टाः भवन्ति, अतः अत्र सम्यक् उत्तरं भवति लिखितनिबन्धपरीक्षायाम्। अग्रिमः प्रश्नः अस्ति, एतावदेव प्रश्नाः आसन्, अतः आशा करोमि भवन्तः अपि परीक्षासन्दर्भे सामान्यरूपेण अपि ज्ञातवन्तः इति। एतस्य शॉर्ट् नोट् अपि वयम् अन्ते एकं वीडियो अपि कुर्मः, यतोहि इदानीं परीक्षा तु अति सन्निकटे एव अस्ति। अतः तावत्पर्यन्तं विरमामि, पुनः मिलामः अग्रिमदिवसे मूल्याङ्कनसन्दर्भे तत्र चर्चां कुर्मः। धन्यवादः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्।